ओम आदित्याय नमः श्री आदित्य स्तोत्रम् तव यद्युदयो न स्याधन्धं जगदिदं भवेत् न च धर्मार्थ कामेषु प्रवर्तेरन्मनीषिणः आधान पशु बन्धेष्टि मंत्र यज्ञ तपः क्रियाः त्वत्प्रसादाद वाप्यन्ते ब्रह्म क्षत्र विशां गणैः यदहर ब्रह्मणः प्रोक्तं सहस्रयुग सम्मितं तस्य त्वमादिरन्तश्च कालज्ञैः परिकीर्तितः मनूनां मनुपुत्राणां जगतो अमानवस्य च मन्वंतराणां सर्वेषां ईश्वराणां त्वमीश्वरः संहारकाले संप्राप्ते तव क्रोध विनिःसृतः संवर्तकाग्निः त्रैलोक्यं भस्मीकृत्यावतिष्ठते त्वद्धीदिति समुत्पन्नाः नानावर्णा महाघनाः सैरावताः शासनयः कुर्वन्त्याभूतसंप्लवम् कृत्वा द्वादशधा आत्मानां द्वादशादित्यतां गतः संहृत्यै कार्णवं सर्वं त्वं शोषयसि रश्मिभिः त्वामिन्द्रमाहुस्त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनः सूक्ष्मं प्रभुस्त्वं ब्रह्म शाश्वतं त्वं हंसः सविता भानुरंशुमाली वृषाकपिः विवस्वामिन्मिहिरः पूषा मित्रो धर्मस्तदैव च सहस्ररश्मिरादित्यस्तपनस्त्वं गवांपतिः मार्तांडो अर्को रविः सूर्यः शरण्यो दिनकृत्तधा दिवाकरः सप्तसप्तिर्थामकेशी विरोचनः आशुगामी तमोग्नश्च हरिताश्वश्च कीर्त्यसे सप्तम्याम् अथवा षष्ट्यां भक्त्या पूजां करोति यः अनिर्विन्नो अनहंकारी तं लक्ष्मीर्भजते नरम् न तेषामापदः सन्ति नाथयो व्याधयस्तथा ये तवानन्यमनसः कुर्वन्त्यर्चनवन्दनम् सर्वरोगैर्विरहिताः सर्वपापविवर्जिताः त्वद्भावभक्त्याः सुखिनो भवन्ति चिरजीविनः त्वम् आपन्नकामस्य सर्वाधित्यं चिकीर्षतः अन्नमन्नपते धातुमभिभितः श्रद्धया अर्हसि ये च ते अनुचराः सर्वे पादोपान्तं समाश्रिताः मूठरारणदण्डाद्यास्तांस्यान्वन्दे अशनिक्षुभान् क्षुभया सहिता मैत्री यश्चान्या भूतमातरः ताश्च सर्वा नमस्यामि पातुं मां शरणागतम् इति श्रीमन्महाभारते अरण्यपर्वणि आदित्यस्तोत्रं सम्पूर्णम् ओम आदित्याय नमः।